गौरीदशकं लीलालब्धस्थापितलुप्ताखिललोकां लोकातीतर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रेणिसमानदितिपुञ्जां गौरीमम्बामम्बुरुहाक्षिमहमीडे प्रत्याहारध्यानसमाधिस्थितिभाजां नित्यं चित्ते निर्वृतिकाष्ठां कलयन्तीं सत्तज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामम्बुरुहाक्षिमहमीडे चन्द्रापीडानन्दितमन्दस्मितवक्त्रां चन्द्रापीडालङ्कृतनीलालकभाराम् इन्द्रोपेन्द्राद्यर्चितपादाम्बुजयुग्मां गौरीमम्बामम्बुरुहाक्षिमहमीडे आदिक्षान्तामक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बप्रसवित्रीं शब्दब्रह्मानन्दमयीं तां तटिताभां गौरीमम्बामम्बुरुहाक्षिमहमीडे मूलाधारादुत्थितवीत्या विधिरन्ध्रं सौरं चान्द्रं व्याप्य विहारज्वलिताङ्गीं येयं सूक्ष्मात् सूक्ष्मतस्तां सुखरूपां गौरीमम्बारुमम्बुरुहाक्षिमहमीडे नित्यः शुद्धो निष्कल एको जगदीशः साक्षी यस्याः सर्वविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नीं गौरीमम्बामम्बुरुहाक्षिमहमीडे यस्याः कुक्षौ लीनमखण्डं जगदण्डं भूयो भूयः प्रादुरभूदुत्थितमेव पत्या सार्धं तां रजताद्रौ विहरन्तीं गौरीमम्बामम्बुरुहाक्षिमहमीडे यस्यामोतं प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामध्यात्मज्ञानपदव्यागमनीयां गौरीमम्बामम्बुरुहाक्षिमहमीडे नानाकारैः शक्तिकदम्बैर्भुवनानि व्याप्य स्वैरं क्रीडति येयं स्वयमेका कल्याणीं तां कल्पलतामानतिभाजां गौरीमम्बामम्बुरुहाक्षिमहमीडे आशापाशक्लेशविनाशं विदधानां पादाम्बोजध्यानपराणां पुरुषाणाम् ईशामीशार्धाङ्गहरां तामभिरामां गौरीमम्बामम्बुरुहाक्षिमहमीडे प्रातःकाले भावविशुद्धः प्रणिधानात् भक्त्या नित्यं जल्पति गौरीदशकं यः वाचां सिद्धिं सम्पदमग्रां शिवभक्तिं तस्यावश्यं पर्वतपुत्री विददाति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपाद्यशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ गौरीदशकं सम्पूर्णम्।